कर्पूरगौरं करुणावतारं संसारसारं भुजगेन्द्रहारं सदा वसन्तं हृदयारविन्दे भवं भवामि सहितं नमामि। ॐ मा हरिः ॐ मा हरिः ॐ मा जगेन जगमय जन्त देवास्तानि धर्माणि प्रथमान्य सन्नः ते हनाकं महिमानः स्वतन्त्र यत्र पूर्वे साध्याः शान्तिदेवाः। ॐ राजाधिराजाय प्रसीयतायिने नमो वयं वै श्रवणाय कूर्महे समे कामान् कामकामाय मह्यं कामेश्वरो वै श्रवणो ददातु। ॐ वेदान्तनाथाय विद्महे